वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको। वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये प्रदायको।
वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्यप्रदायको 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 वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्ति
शान्तिसौख्ये प्रदायको वन्दे वक्रतुण्डं च गौरीदेवी महेश्वरीं भक्ताभीष्टप्रदो देवो शान्तिसौख्ये